पदास्तितं च करोति भिक्षु पथेह हीनम् चौरैद्र दुष्टस्तुतवान् जगत्त्रयोऽपि बदीयनामापि श्रुतवान् मया कदापि धनं च मानं च तथेन्द्रियाणि प्राणं च हृत्वा मम सर्वमेव पलायसे कुत्र धृतौदचौर तं भक्तिदन्मासि मया छिन्न शिखोरं यमपाशबन्धं भिन्न सिधीमं भवपाशबन्धं छिन्न सि सर्वस्व समास्तबन्धं नैवात्मने भक्त कृतं तु बन्धम् मन्मानसेताम् सराशिघोरम् करागृहे दुःख मये निबद्ध लभ सहे चौर हरे चिराय शौच जदोषे चितमेव दण्डम् करागृहे वस सदा हृदय मदीये मदभक्ति पास दृढ़ बंधन निश्चल सन त्वां कृष्ण हे प्रलय कोटि शतांतरे सर्वस्व चौर पूजनाति मोचयामि व्रजे प्रसिद्धम नवनीत चौरम गोपांगनानं च दुकूलचौरम् अनेक जन्म जित पाप चौरम् चौराग्रगण्यम् पुरुषं नमामि चौराग्रगण्यम् पुरुषं नमामि चौराग्रगण्यम् चौराग्रगण्यम् पुरुषं नमामि चौराग्र
गण्यं पुरुषं नमामि सर्वे।